श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। इदानीं वयं प्रतीयमानार्थस्य काव्यात्मत्वविषयं पश्यामः। पूर्वमस्माभिः योऽर्थः सहृदयश्लाघ्यः इत्यादि कारिका पठिता। तत्र सहृदयश्लाघ्यस्य अर्थस्य वाच्यः प्रतीयमानश्चेति द्वौ भेदौ भवतः इति ज्ञातमस्माभिः। सहृदयश्लाघ्यः अर्थः ध्वनिः भवति, तस्य वाच्यः प्रतीयमानश्चेति भेदद्वयं। तत्रापि वाच्ये वस्तुरूपः ध्वनिः अलङ्काररूपः ध्वनिश्च अन्तर्भवति। इत्युक्ते वस्तुध्वनिः अलङ्कारध्वनिः वाच्यः भवति इति अर्थः न। वस्तु पुनः अलङ्कारः कदाचित् वाच्यावपि भवतः, कदाचित् भवेयुः। सर्वत्रापि वाच्यौ इति न, व्यङ्ग्यौ एव कदाचित् वाच्यौ अपि भवितुमर्हतः। किन्तु प्रतीयमानः यः वर्तते सः रसरूपः। आनन्दवर्धनः एव उक्तवान्, रसरूपं वस्तु नाम रसरूपः अर्थः प्रतीयमानार्थः यः भवति स्वप्नेपि न वाच्यः इति, सदापि व्यङ्ग्य एव। वस्तुतः यः अर्थः सहृदयश्लाघ्यः इत्यस्याः कारिकायाः अर्थबोधे प्रायेण सर्वेपि भ्राम्यन्ति। अयम् आनन्दवर्धनः कथयति यत् सहृदयैः श्लाघनीयः ध्वनिरूपः यः अर्थः अस्ति। योऽर्थः सहृदयश्लाघ्यः इत्यत्र अर्थशब्दस्य कः अर्थः? ध्वनिरूपः अर्थः इत्यर्थः। तस्य अर्थस्य वाच्यः प्रतीयमानश्चेति द्वौ भेदौ। तत्र वाच्यः इति कथनं? वस्तुध्वनेः अलङ्कारध्वनेश्च पूर्वावस्थामाकलय्य वर्तते। इत्युक्ते अलङ्कारः वाच्यः खलु, किञ्चन वस्तु अपि वाच्यः, परन्तु यत्र वाच्यः भवति वस्तु तत्र केवलं वस्तु, सः वस्तुरूपः अर्थः। परन्तु वस्तु यत्र प्रतीयमानं भवति तदा वस्तुध्वनिः इति उच्यते। अलङ्कारोऽपि तथैव। उपमारूपकादि अलङ्काराः वस्तुतः वाच्यालङ्काराः। इदानीं मम्मटादिभिः पुनः विश्वनाथेन एवम् अलङ्काराः निरूपिताः तेषां ग्रन्थेषु, जगन्नाथेन एवं। परन्तु विश्वनाथादिभिः ये अलङ्काराः निरूपिताः ते वाच्यालङ्काराः, वाच्यरूपेण ये वर्तन्ते ते। किन्तु ते एव उपमाद्यलङ्काराः यदा प्रतीयमानाः भवन्ति तदा अलङ्कारध्वनिः इति उच्यते। अतः वस्तुनः अलङ्कारस्यापि वाच्यरूपमपि अस्ति, ध्वनिरूपमपि अस्ति। यदा अलङ्कारः ध्वन्यते तदा अलङ्कारध्वनिः इति उच्यते। परन्तु अलङ्कारध्वनिः इति शब्दस्तु न सङ्गच्छते, अलङ्कार्यध्वनिः इति भवेद् वस्तुतः। तथापि पूर्वावस्थाम् आकलय्य, ब्राह्मणश्रमणन्यायेन इति पूर्वम् उक्तं खलु, तथा अलङ्कारध्वनिः इति उच्यते। एतौ द्वौ भेदौ इत्युक्ते वस्तु अलङ्कारौ वाच्यौ अपि भवतः। तदेव उक्तं खलु, मम्मटादिभिः यन्निरूपितमस्ति उपमाद्यलङ्काराः वाच्यत्वेन निरूपिताः सन्ति, तेन वाच्यरूपमपि अस्ति तेषां। पुनः यदा प्रतीयमानाः भवन्ति तदा व्यङ्ग्यत्वमपि अस्ति। अर्थात् तौ एव वस्तु अलङ्कारौ यदा व्यञ्जनाव्यापारमाध्यमेन व्यज्येते तदा ध्वनिः, यदा च अभिधावृत्त्या साक्षात् सङ्केतितत्वेन उच्येते तदा वाच्यौ। अर्थात् इमौ कदाचिद् वाच्यतामपि सहेते वस्तु अलङ्कारौ। अत एव कारिकायां वाच्यरूपेण अनयोः कथनं जातम्। वाच्यप्रतीयमानाख्यौ इति अस्ति खलु, तत्र वाच्य इति शब्दात्
एतदेव उक्तम् आनन्दवर्धनेन। वस्तु अलङ्कारौ कदाचित् वाच्यावपि भवतः इति। प्रतीयमानः पुनः रसरूपः भवति, स्वप्नेपि न वाच्यः इति यदुक्तं। केवलं व्यञ्जनावृत्तिगम्य एव अयमेव अर्थः वस्तुतः काव्यस्य आत्मा। एतत् सर्वमपि पूर्वस्मिन् कस्मिंश्चित् पाठे सविस्तरम् अस्माभिः दृष्टमेव। इदानीं काव्यस्य आत्मभूतस्य रसध्वनेः विवेचनं क्रियते। अयं रसध्वनिरेव काव्यस्य आत्मा। अयमेव अर्थः नाम रसध्वनिरूपः अर्थः प्रतीयमानार्थरूपेण ग्रन्थे लिखितः अस्ति। वाच्यप्रतीयमानाख्यौ इत्यत्र प्रतीयमानशब्देन रसध्वनिरेव सूचितमस्ति आनन्दवर्धनाचार्येण। आदिकाव्यत्वेन प्रसिद्धे रामायणे अपि अयमेव रसरूपः अर्थः काव्यस्य आत्मभूतः भवति। आदिकाव्यात् प्रभृति सर्वेषु काव्येषु अपि रस एव आत्मा भवति, न तु वस्तुमात्रम् अलङ्काराः वा। अयञ्च रसः कवेः मनसि स्थायीरूपेण तिष्ठतः भावस्य काव्यरूपेण निश्यन्दस्वरूपः भवति। यः रसः कवेः मनसि स्थितः सः रसः काव्यरूपेण बहिरागच्छति। एतत् सर्वमपि वयम् इतः परं पठामः।